पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे वृन्दावनचरं वल्लभी जनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम् पुनरावर्तनं कुर्मः। अधर्मेण पीडिता भूदेवी मम रक्षणार्थं भवद्भिः किमपि करणीयमस्ति इति देवेभ्यः प्रार्थना कृतवती। तां प्रार्थनां श्रुत्वा देवाः कं निर्णयं कृतवन्तः इति अस्मिन् श्लोकतः वयं पश्यामः। इति ते भूतधारिण्या निसृष्टार्थादिवौकसः अविदुस्तत्प्रियस्यैव तद्भारहरणं क्षमम् इति श्लोकः। अन्वयं पश्यामः। अविदुः इत्येव क्रियापदमस्ति अत्र। अविदुः इत्युक्ते चिन्तितवन्तः इति अर्थः। के अविदुः? दिवौकसः। दिवौकसः इत्युक्ते देवाः। कीदृशाः दिवौकसः? ते दिवौकसः। पुनः कीदृशाः दिवौकसः? निसृष्टार्थाः दिवौकसः। निसृष्टार्थाः इत्युक्ते बोधिताः, those people who were informed इति अर्थः तत्र। कया निसृष्टार्थाः? भूतधारिण्या। भूतधारिण्या केन प्रकारेण निसृष्टार्थाः इति। दिवौकसः किम् अविदुः? क्षमम्। क्षमम् इत्युक्ते शक्यं, शक्यते इति अर्थः। दिवौकसः किं क्षमम् अविदुः? तद्भारहरणम्। कस्य तद्भारहरणं क्षमं विदुः? तत्प्रियस्य एव। इदानीम् अन्वयं पश्यामः। भूतधारिण्या इति निसृष्टार्थाः ते दिवौकसः तत्प्रियस्य एव तद्भारहरणं क्षमम् अविदुः इति अर्थः। अग्रिमं श्लोकं पश्यामः। अग्रिमं श्लोकं भगिनी। पुरस्कृत्य जगद्धात्रीं मनसोऽपि पुरःसराः दुग्धोदधिशयं देवं दूरमेत्याभितुष्टुवुः। अभितुष्टुवुः इति अत्र क्रियापदम्, इत्युक्ते स्तुतिं कृतवन्तः इति अर्थः। के अभितुष्टुवुः? अत्र तु अध्याहृतमस्ति, वयं सौकर्यार्थम् अनन्तरं वयं जानीमः अपि। देवाः अभितुष्टुवुः इति। कथं भूताः देवाः? पुरःसराः देवाः। देवाः कम् अभितुष्टुवुः? देवं। कीदृशं देवं? दुग्धे दधिशयम् इत्युक्ते क्षीरसागरे यः शयमानः अस्ति तं देवम् अभितुष्टुवुः। देवाः किं कृत्वा अभितुष्टुवुः? पुरस्कृत्य। कां पुरस्कृत्य? जगद्धात्रीं। कस्य अपेक्षया अपि? मनसः अपि अपेक्षया महता वेगेन देवाः अभितुष्टुवुः। पुनः किं कृत्वा अभितुष्टुवुः? एत्य। एत्य इत्युक्ते तत्र गत्वा इति। वैकुण्ठं गत्वा। कुत्र एत्य? दूरं। देवाः, अन्वयं पश्यामः। देवाः जगद्धात्रीं पुरस्कृत्य मनसः अपि पुरःसराः सन्तः दूरम् एत्य दुग्धोदधिशयं देवम् अभितुष्टुवुः इति तत्र अन्वयम्। तावदेव भगिनी।
नमः सर्वेभ्यः। सर्वे अपि देवाः ब्रह्ममुखाः देवाः, ब्रह्मदेवं पुरस्कृत्य इन्द्रादयः सर्वे अपि देवाः क्षीराब्धिं प्राप्तवन्तः। क्षीराब्धिः एव देवैः सह, देवाः क्षीराब्धौ एव देवाः भगवतः दर्शनं प्राप्स्यन्ति। किमपि निवेदनीयं चेत् तदेव तेषां प्रत्यक्षीकरणाय स्थलं भवति। तत्र गत्वा तन्नाम वैकुण्ठम् अपि ते गन्तुं न शक्नुवन्ति, न पारयन्ति। क्षीराब्धौ एव भगवतः दर्शनं प्राप्य तत्र तत्र आत्मनः क्लेशं निवेदयन्ति देवाः। इदानीं क्षीराब्धिं कथं प्राप्तवन्तः इति दृष्टम् अस्माभिः। महता वेगेन, तथा वेगेन गतवन्तः यत् मनसः अपेक्षया अपि वेगवन्तः असन्ते इति। काम् अग्रे कृत्वा गतवन्तः? भूदेवीं। सा एव इदानीं क्लेशापन्ना अस्ति। तर्हि तस्याः परिहारः भवेत्। सा एव देवान् कुत्र गत्वा निवेदितवती? वयं दृष्टवन्तः मेरु मध्ये। तर्हि भूदेवी देवान् प्रार्थितवती। देवाः भूदेवीं पुरस्कृत्य सर्वे अपि वेगेन क्षीराब्धिं गत्वा भगवतः पुरतः ते इदानीं स्थितवन्तः। केन कारणेन? अस्याः प्रियः, भूदेव्याः प्रियः विष्णुः भगवान् एव समस्यायाः परिहारं कर्तुं पारयति इति जानन्तः ते देवाः गतवन्तः इत्यादिकं वयं दृष्टवन्तः। इदानीं ते स्तुवन्ति, भगवन्तं स्तुवन्ति। केन प्रकारेण स्तुवन्ति इति विषयः अस्मिन् श्लोके। इदानीं श्लोकं पठ्यते, भवन्तः अपि अनुवदन्तु। त्रिवेदी मध्यदीप्ताय मध्यदीप्ताय धाम्ने पञ्चहेतये त्रिधाम्ने पञ्चहेतये वरदाय नमस्तुभ्यं वरदाय नमस्तुभ्यं बाह्यान्तरहविर्भुजे हविर्भुजे त्रिवेदी मध्यदीप्ताय त्रिधाम्ने पञ्चहेतये वरदाय नमस्तुभ्यं बाह्यान्तरहविर्भुजे। चतुर्थी बहुलश्लोकः एषः। नमः इति एकं पदं त्यक्त्वा इतराणि सर्वाण्यपि पदानि चतुर्थ्यां सन्ति, चतुर्थी विभक्त्याम्। अतः सरलः अन्वयः अपि तुभ्यं नमः। कीदृशाय तुभ्यं नमः इति द्रष्टव्यम्। आदौ पदच्छेदं कुर्मः। त्रिवेदी मध्यदीप्ताय त्रिधाम्ने पञ्चहेतये वरदाय नमः। अत्र नमः इति पृथक् स्यात्। नमः तुभ्यं बाह्यान्तरहविर्भुजे। इदानीं नमः अस्तु, अस्तु इति अध्याहारं कुर्मः चेत् क्रियापदान्वेषणे तुभ्यं नमः। कस्मै नमः? तुभ्यं नमः। कीदृशाय तुभ्यम् इति सर्वाण्यपि पदानि चतुर्थी विभक्त्यां सन्ति। अतः साक्षात् तानि पदानि एव उच्चारयामि। त्रिधाम्ने तुभ्यं नमः, त्रिवेदी मध्यदीप्ताय तुभ्यं नमः, पञ्चहेतये तुभ्यं नमः, वरदाय तुभ्यं नमः, बाह्यान्तरहविर्भुजे तुभ्यं नमः इति पदम्। अतः अन्वयः एवं भवति।
त्रिवेदी मध्यदीप्ताय पंचहेतये वरदाय बाह्यांतरविर्भुजे त्रिधाम्ने तुभ्यं नमः। प्रतिपदार्थं द्रक्ष्यामः। अत्र बहुव्रीहि समासः अपि बहुत्र प्रयुक्तः अस्ति। त्रिवेदी मध्यदीप्ताय, दीप्यते, देदीप्यते, प्रकाशमानः अस्ति। कुत्र प्रकाशमानः अस्ति? त्रिवेदी मध्ये। त्रयाणां वेदानां समाहारः भवति त्रिवेदी। तस्याः मध्ये प्रकाशते भगवान्। इत्युक्ते वेदैः, स्तुतिरूप वेदैः, वेदानां स्तुतिभागः अस्ति अथवा व्याख्यानभागः अस्ति। तत्र प्रतिपाद्यतया, तत्र सर्वत्र प्रतिपादनं भवति भगवतः विषये। तत्र सः प्रकाशते, दीप्यते। तर्हि त्रिवेदी मध्यदीप्ताय परमात्मा इत्यादि विषयाः यत्र यत्र भवति तत्र सर्वत्र। द्वितीयं पंचहेतये। हेतिः नाम आयुधम्। पंचहेतयः यस्य, यस्य पंच आयुधानि सन्ति। कानि आयुधानि वयं जानीमः। प्रसिद्धानि आयुधानि शङ्खः, चक्रं, गदा, खड्गः, धनुः इति। एतानि आयुधानि धारयति भगवान्। अतः पंचहेतिः। पंचहेतयः यस्य सः पंचहेतिः, तस्मै पंचहेतये। पुनः कीदृशाय? वरदाय, वरं ददाति, भक्तानाम् अभीष्टप्रदाय। बाह्यांतर हविर्भुजे। सुन्दर पदम् एतत्। वयं जानीमः यज्ञस्य अधिष्ठातृ देवता भवति भगवान् महाविष्णु। तर्हि हविः भुङ्क्ते। बाह्यं हविः भुङ्क्ते, आन्तरं हविः च भुङ्क्ते। तद् कथं? बाह्यं हविः किं किं भवति? चरु, पुरोडाश इत्यादि बाह्यं हविः। यद् जुहोति यज्ञकर्ता, तत् हविः भुङ्क्ते। आन्तरहविः, आन्तरहविः नाम प्रपदनं। जीवरूपः यत् आत्मसमर्पणं करोति तद् हविः अपि भुङ्क्ते। तर्हि बाह्यं हविः, आन्तरं हविः इति तदुभयं भुङ्क्ते इति बाह्यांतर हविर्भुक्। चतुर्थी प्रयोगः अत्र बाह्यांतर हविर्भुजे। अग्रे त्रिधाम्ने। धाम इत्युक्ते वसतिः, वासस्थलं, गृहम् इति। त्रीणि धामानि अस्य मुख्यतया। यद्यपि सर्वगतः सर्वान्तर्यामी अस्ति परमात्मा भगवान्, किन्तु अत्र सः आत्मानं प्रकटयति साक्षात्काराय, दर्शनाय। क्षीराब्धिः, रविमण्डलः, अनन्तरं परमपदम् इति वैकुण्ठम्। तर्हि त्रीणि धामानि, क्षीराब्धि, रविमण्डल, परमपदरूपाणि त्रीणि स्थानानि यस्य, तादृशाय। सूर्यमण्डलमध्यवर्ती श्रीमन्नारायणः इति श्लोकं वदामः वयं। क्षीराब्धिः, रविमण्डलं, परमपदम् इति त्रीणि स्थानानि यस्य, तस्मै त्रिधाम्ने तुभ्यं नमः। एवं भूताय ते नमस्कारः इति प्रतिपदार्थः। तात्पर्यं द्रक्ष्यामः अधुना। अत्र कविः कथं ते स्तुवन्ति इति वदति। कथं स्तुवन्ति? तस्य गुणान्, तस्य लीलाः च वदन्ति। वेदवेद्याय, त्रिवेदी मध्यदीप्ताय इति अस्ति किल, अन्यत्र अपि अस्ति, निगूढः अस्ति, किन्तु वेदः
भगवन्तं परमात्मानं सम्यक् शब्दैः अर्थैः च प्रकाशयति तर्हि वेदैः वेद्यः भवति सः त्रिवेदी मध्यदीप्ताय पञ्चायुधाय पञ्च आयुधानि यस्य पञ्चहेतये पञ्चायुधाय वरदाय भक्तेभ्यः अभीष्टं प्रददाति इति वरदाय पुरोडाशादि बाह्य हविषः जीवरूपान्तर हविषः च जीवरूपं यत् आन्तरं हविः अस्ति तत् च भुङ्क्ते तादृश भोक्त्रे चतुर्थी विभक्तिः भोक्ता भोक्त्रे पुनः क्षीराब्धि सूर्यमण्डल परमपदरूप धामत्रयवते धामत्रयवान् अस्ति परमात्मा धामत्रयवते पुरुषोत्तमाय तुभ्यं नमः इति ते स्तुवन्ति भगवन्तम्। अधुना वयं विशेष अंशाः के इति पश्यामः। त्रिधाम्ने इति पदं यदा पश्यामः तदा कश्चन संशयः उदेति। कारणम् अग्नेः अपि त्रिधाम त्रिधामा इति एक नाम अस्ति। अग्नेः प्रतीतिः स्यात् इति प्रश्नः यदि उदेति जाठराग्निः दावाग्निः वाडवाग्निः इति किन्तु अन्यपदानि भगवन्तं विष्णुम् एव निर्दिशन्ति तमेव व्याख्यान्ति इति हेतोः अत्र अग्नेः न अपितु विष्णोः स्तवनम् इति उच्यते। पञ्चहेतये इत्यादि विशेषणबलात् अन्य विशेषणानि यानि सन्ति अग्नेः अपेक्षया भगवतः वैलक्षण्यं ज्ञापयन्ति। एतेभ्यः पदेभ्यः वयं भगवतः वैलक्षण्यं कस्मात् विलक्षणः अग्नितः त्रिधामा इति एकं पदं स्वीकुर्मः चेत् अग्नेः प्रतीतिः अपि भवति भगवतः अपि भवेत् किन्तु इतरपदानि सर्वाण्यपि भगवतः वैलक्षण्यं बोधयन्ति। भगवतः अग्नेः च अयं भेदः अस्ति। भेदत्रयम् उच्यते अत्र। अग्निः सप्तहेतिः भवति सप्तज्वालः सप्तजिह्वः इति वयं पश्यामः अग्नेः पर्यायपदम् अमरकोशेऽपि। भगवान् स्तु पञ्चहेतिः पञ्चायुधवान् इति। कानि आयुधानि अमरकोशे श्लोकः एव अस्ति। शङ्खो लक्ष्मीपतेः पाञ्चजन्यः चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शारङ्गं मुरारेः श्रीवत्सो लाञ्छनं स्मृतम् इति। शङ्खः पाञ्चजन्यः चक्रं सुदर्शनं खड्गः कौमोदकी गदा कौमोदकी क्षम्यतां गदा कौमोदकी खड्गः नन्दकः चापः अथवा धनु शार्ङ्गम् इति एतानि पञ्चायुधानि भगवतः। पुनः अग्निः श्रीमात्रप्रदः। प्रसिद्धः अयं श्लोकः अस्ति श्रियमिच्छेत् हुताशनात् इति। हुताशनात् अग्नितः श्रियम् इच्छेत्। आरोग्यं भास्करादिच्छेत् ज्ञानमिच्छेत् शङ्करात् श्रियमिच्छेत् हुताशनात् मोक्षमिच्छेत् जनार्दनात् इति प्रसिद्धः श्लोकः। श्रियं हुताशनः श्रियं प्रयच्छति किन्तु भगवान् सर्वप्रदः अपवर्गः मोक्षः च इति सर्वमपि प्रददाति प्रयच्छति भक्ताय। अग्निः बाह्यमेव हविः भुङ्क्ते। अग्नेः एक नाम अस्ति किल हविर्वाहनः किन्तु भगवान् बाह्यांतर हविर्भुक् अस्ति। आन्तरं हविः अपि अन्तर्यामी रूपेण विद्यमानः आन्तरं हविः अपि भुङ्क्ते। भक्तस्य आन्तरं हवि आत्मसमर्पणं यदि भक्तिभावरूपं तदपि भुङ्क्ते। एवं अत्र अग्नेः अपेक्षया वैलक्षण्यं सूचितम्। अनन्तरं वरदः इति पदमपि एतदेव सूचयति। आन्तरं हविः स्वीकुर्वन् आत्मानम् एव वरं ददाति। बाह्यं हविः स्वीकरोति चेत्
अभीष्टं वरं ददाति। आन्तरं हविः स्वीकरोति चेत् किं प्रयच्छति भक्ताय? आत्मानमेव प्रयच्छति, आत्मानमेव यच्छति। एकान्तिनः भक्ताः भगवन्तमेव प्रार्थयन्ते किल, तर्हि सः आत्मानमेव ददाति इति। इदानीं वयं पदविवरणं पश्यामः। त्रिवेदी मध्यदीप्ताय इति अस्ति समासः। त्रयाणां वेदानां समाहारः त्रिवेदी। त्रिवेद्याः मध्ये दीप्तः, त्रिवेदी मध्यदीप्तः तस्मै। पञ्चहेतये, पञ्चहेतयः, हेतिः इत्युक्ते आयुधं। पञ्चहेतयः यस्य सः पञ्चहेतिः तस्मै। वरदाय, वरं ददाति इति वरदः तस्मै। उपपदं बाह्यान्तरहविर्भुजे, हविः भुङ्क्ते इति हविर्भुक्, अत्रापि उपपदं। बाह्यं च आन्तरं च बाह्यान्तरे द्वन्द्वं। बाह्यान्तरयोः हविर्भुक्, बाह्यान्तर हविर्भुक् तस्मै। हविर्भुक् इति जकारान्त पुल्लिङ्गः हविर्भुज् शब्दः। भुक् भुजौ भुजः, चतुर्थ्यां हविर्भुजे इति भवति। त्रिधाम्ने, त्रीणि धामानि यस्य सः त्रिधामा। धामन् शब्दः नकारान्त नपुंसकलिंग शब्दः, पृथक् शब्दः। धाम, धामनी, धावानि यथा कर्मन् शब्दः भवति तथा, किन्तु समासान्ते, बहुव्रीहि समासान्ते यदि विशेषणपदं भवति किल, बहुव्रीहि, यदि पुल्लिङ्गं भवति तर्हि त्रिधामन् इति आत्मन् शब्दः इव रूपं प्राप्नोति। तर्हि आत्मा, आत्मानौ इति भवति किल, तथैव त्रिधामा इति रूपं भवति। प्रथमा एकवचनं, प्रातिपदिकं तु त्रिधामन्। तस्य चतुर्थी रूपम् आत्मने इव त्रिधाम्ने तस्मै। तुभ्यं नमः। नमः इति उपपदं, तेन सह उपपदविभक्तिः चेत् स्वस्ति, स्वाहा, स्वधा, अलं, वषट् योगात् चतुर्थी विभक्तिः भवति। अतः नमयोगे चतुर्थी। एकवारं श्लोकं तस्य अन्वयं च पश्यामः। त्रिवेदी मध्यदीप्ताय त्रिधाम्ने पञ्चहेतये वरदाय नमस्तुभ्यं बाह्यान्तरहविर्भुजे। त्रिवेदी मध्यदीप्ताय त्रिधाम्ने पञ्चहेतये वरदाय बाह्यान्तरहविर्भुजे तुभ्यं नमः। अग्रिमं श्लोकं पश्यामः। अनन्याधीनमहिमा अनन्याधीनमहिमा आधीनपरवैभवः आधीनपरवैभवः दयाधीनविहारस्त्वं दयाधीनविहारस्त्वं प्रणतान् परिपाहिनः प्रणतान् परिपाहिनः। अनन्याधीनमहिमा स्वाधीनपरवैभवः दयाधीनविहारस्त्वं प्रणतान् परिपाहिनः। पदच्छेदः पुनः स्तवनमेव भवति भगवतः। अनन्याधीनमहिमा स्वाधीनपरवैभवः दयाधीनविहारस्त्वं प्रणतान् परिपाहि नः। अत्र अधीनपदस्य
त्रिषु अपि पदेषु प्रयोगः दृश्यते। क्रियापदं किम्? अन्वयं कर्तुं क्रियापदम् अपेक्षितं। परिपाहि, परिरक्ष इति क्रियापदम्। कर्तृपदं किं? कः? त्वं परिपाहि। कीदृशः त्वम्? अत्रापि त्रीणि विशेषणपदानि। अनन्याधीनमहिमा त्वं, स्वाधीनपरवैभवः त्वं, दयाधीनविहारः त्वं। कर्मपदं किं? त्वं कान् परिपाहि? नः, अस्मान्। कीदृशान् नः? प्रणतान्। अन्वयः अनन्याधीनमहिमा, स्वाधीनपरवैभवः, दयाधीनविहारः त्वं, प्रणतान् नः परिपाहि। प्रतिपदार्थः अनन्याधीनमहिमा। महिमन्न शब्दः पुल्लिङ्गपदं। महिमा, महिमानौ, महिमानः। स्वाधीनशक्तिः इति अर्थः। भगवतः शक्तिः तस्य एव अधीने अस्ति। अस्माकं शक्तिः तथा न। अस्मिन् क्षणे अहं हस्तम् उन्नेतुं शक्नोमि, अस्मिन् क्षणे किमपि वक्तुं पारयामि, किन्तु अग्रिमक्षणे मुखतः शब्दः बहिरागच्छति इति वक्तुं न शक्यते। तथैव शरीरम् अग्रे एकपादं स्थापयितुं शक्नोमि वा इति न जानामि। तथैव सर्वेषां भूतानां, किन्तु भगवतः शक्तिः तस्यैव अधीने अस्ति। स्वाधीनपरवैभवः, परेषां ब्रह्मादीनां शक्तिः अथवा वैभवं यस्य अधीने सन्ति। परेषां वैभवः, अन्येषां वैभवः इत्युक्ते ऐश्वर्यं, विभूतिः, तेषां विशेषसामर्थ्यं यदस्ति, विभूतिः अस्ति, तदपि भगवतः अधीने एव अस्ति। दयाधीनविहारः, किन्तु भगवान् यदा अवतरति भूम्याम् अथवा अवतारं स्वीकरोति, तदा प्रश्नः भवति, भगवतः अवतारस्य कारणं किं? जीवस्य जन्मनः कारणं किं भवति? कर्म। कर्मवशात् जीव जन्म प्राप्नोति। किं भगवान् अपि स्वकर्मवशात् जन्म प्राप्नोति वा इति प्रश्ने कृते न इति उत्तरं भवति। कारणं सः कृपावशात् अवतरति। दयाधीनविहारः, यदा भूमिं प्रति आगत्य विहरति, अवतारं स्वीकृत्य जीवनं करोति, तदा सः रावणाधिवधरूप व्यापारान् यान् करोति, तद् कृपावशात् करोति, न तु कर्मवशात्। अतः दयानिमित्तकः रावणाधिवधरूपः व्यापारः यस्य, तादृशः त्वं हे भगवन्, भवान् प्रणतान् नः। वयं प्रणामं कुर्वन्तः स्मः किल, अस्मान् वन्दमानान् अस्मान्। परिपाहि, परिरक्ष, परितः पाहि, सर्वप्रकारेण संरक्ष इति तेषां प्रार्थना भवति, स्तवनं भवति। इदानीं वयं तात्पर्यं पश्यामः। हे भगवन् इति तेषां स्तुतिः, ते वदन्ति, हे भगवन्, तव शक्तिः स्वतन्त्रा, न अन्याधीना। भवान् न परतन्त्रः, अपि तु स्वतन्त्रः। अन्येषां वैभवः तु त्वदधीना, किन्तु अन्येषां सर्वेषामपि जीवानां, देवानाम् अपि वैभवः तु त्वदधीना, तव अधीने अस्ति। अन्ये कर्मवशात् जन्म लभन्ते, किन्तु तव जन्म विहार लीलाः कृपावशात् भवन्ति। यथा परमदयालुः त्वं पुरा हिरण्याक्ष रावणवधादि रूपेण व्यापारेण
लोकं रक्षितवान् तथा अस्मान् अपि परिरक्ष इति प्रार्थना। इदानीं वयम् एतेषां त्रयाणां विशेषणपदानामपि प्रमाणश्लोकान् पश्यामः भगवद्गीतातः। अनन्याधीनमहिमा इति अस्ति। अत्र किं तात्पर्यम् इति चेत् यद्यपि भगवान् अन्तर्यामिरूपेण अस्ति, जीवः तत्र अन्तर्यामिरूपेण, किन्तु भगवान् वदति मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः। सर्वे मयि सन्ति, अहं तेषु न अस्मि इति वदति। तत्र अहं न अस्मि इति अन्तर्यामिरूपेण नास्मि इति न अर्थः। सर्वे माम् आश्रयन्ति किन्तु अहं कमपि न आश्रयामि इति तात्पर्यम्। न चाहं तेषु अवस्थितः इति पदस्य अत्र अनन्याधीनमहिमा। कमपि आश्रयेण परवैभवः। गीतायाम् अपि प्रतिभा कौशलम् अस्ति, तत् सर्वं भगवतः अंशः इति वदामः किल। यद्यत् विभूतिमत्सर्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम्। परवैभवः अन्येषां या विभूतिः अस्ति, यद्यद् ऐश्वर्यम् अस्ति तदपि भगवतः अंशं मन्यस्व इति अत्र तात्पर्यम्। दयाधीनविहारः। भगवान् वदति अहं सम्भवामि। कथं सम्भवामि? मम एव संकल्पेन आत्ममायया सम्भवामि, न तु कर्मवशात्। अजोऽपि सन् अव्ययात्मा भूतानाम् ईश्वरोऽपि सन्। ईश्वरः अस्मि भूतानां। प्रकृतिं स्वाम् अधिष्ठाय, उपरि अस्ति किल स्वाधीनपरवैभवः, तथा प्रकृतिं स्वाम् अधिष्ठाय आत्ममायया अहं सम्भवामि, अहम् अवतारं स्वीकरोमि इति वदति। इदानीं वयं पदविवरणं द्रक्ष्यामः। अनन्याधीनमहिमा, स्वाधीनपरवैभवः, दयाधीनविहारः इति त्रीण्यपि पदानि। अन्येषाम् अधीनः, अन्याधीनः, न अन्याधीनः, अनन्याधीनः। अनन्याधीनः महिमा यस्य सः अनन्याधीनमहिमा। बहुव्रीहिः। स्वाधीनपरवैभवः, स्वस्य अधीनः स्वाधीनः, परेषां वैभवः परवैभवः। स्वाधीनः परवैभवः यस्य सः, स्वस्य अधीनः किल परवैभवः। दयाधीनविहारः, दयायाः अधीनः दयाधीनः, दयाधीनः विहारः यस्य सः, दयाधीनविहारः। प्रणतान् इति पदं प्र उपसर्गपूर्वक नम् धातोः तप्रत्ययान्तं रूपम्। अकारान्त पुल्लिङ्गः प्रणतशब्दः, द्वितीया विभक्तिः बहुवचनं प्रणतान्। परिपाहि, परि उपसर्गपूर्वक पा रक्षणे, पाति, पातः पान्ति। लोट् मध्यमपुरुषः एकवचनं परिपाहि। श्लोकं पठिष्यामः। अनन्याधीनमहिमा स्वाधीनपरवैभवः दयाधीनविहारस्त्वं प्रणतान् परिपाहिनः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्तिः शान्तिः शान्तिः।
विषयाः सन्ति चेत्